श्रीगोमात्रे नमः। अद्य दिवसः तिथिवारनक्षत्रम् आङ्ग्लेयसंवत्सरप्रकारेण 2020 फेब्रवरी मासे 22 दिनाङ्कः आदिवासरः। इदानीं सनातनपञ्चाङ्गप्रकारेण श्रीविश्ववसुनामसंवत्सरे उत्तरायणे शिशिरऋतु फाल्गुणमासे शुक्लपक्षे रविवासरे षष्ठीतिथौ भरणीनक्षत्रे। अद्य संज्ञा छाया संध्या प्रियपत्याः सूर्यदेवस्य अत्यन्तप्रीतिदिवसः। एषः देवः ज्ञानकारकः। सर्वेषामपि शुभभानुवासरः शुभमस्तु तदास्तु। अद्य सूर्यदेवस्य नामस्मरणमुत्तमम्। अधुना अहं सूर्यदेवः प्रीत्यर्थम् एकं श्लोकं पठामि। वन्दे संज्ञा छाया संध्या प्रियपतिं सूर्यम् अश्विनौ मन्दयमयमुना प्रियपितरं मार्ताण्डम्। अहं सूर्यदेवं नमामि यः संज्ञादेव्याः छायादेव्याः सन्ध्यादेव्याः च एतेषां त्रिसॄणां देवीनां प्रियतमः पतिः अस्ति। तथा अश्विनोः मन्दस्य यमधर्मराजस्य यमुनानद्याः च परमप्रियपिता अस्ति।